गणानाम् त्वा गणपतिगम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सेदसादनम् श्रीमहागणपतये नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतोत इषभे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यात इषः शिवतमा शिवम् बभूवते धनुः। शिवा शरव्यायातवतया नो रुद्रमृडया। याते रुद्रशिवा तनोरघोरापापकाशिनी। अयानस्तनुभाषन्तमया गिरिशन्ताभिजागशीः। यामिषम् गिरिशन्तहस्तेऽपि भर्ष्यस्तवे। शिवाङ्गिरित्रताङ्कुरमाहिगुंसेः पुरुषम् जगत्। शिवेन वचसा त्वा गिरिशाच्छापदामसि। यथा नः सर्वमिज्जगदयक्ष्मगो समः असत्। अध्यवाचदथ भक्ता प्रथमो देव्याभिषक्। अहेगश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः। असो यस्ताम्र अरुण उत बभ्रः सुमङ्गलः। ये चेमागो रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाखम्हेण ईमहे। असौ यो वसत्पतिनेरग्रीवो विलोहितः। उतैनम् गोपा अदृशन्नदृशन्नदहार्यः। उतैनम् विश्वाभूतानि च दृष्टा मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अथो ये अस्य सत्त्वानो हन्तेभ्यो करम् नमः। प्रमुञ्च धन्वनस्तमुभजोरात्मिजोर्जाम्। याश्च ते हस्त इषवः पराता भगवोऽवपा। अवतत्यधनस्त्वगम् सहस्राक्षशते शुधे। निषेर्यशल्यानाम् मुखाशुबालः सुमना भव। वित्यज्यम् धनुः कपर्दिना विशल्यो बाणवागो उत। अनेशन्नश्चेषव आभुरस्य निषङ्गतिः। याते हेतुम् मेढष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधाय नादताय धृष्णवे। उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने। परिते धन्वनो हेतुरस्मान् वृणत्व विश्वतः। अथो य इषदस्तभारे अस्मन्निषेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय। त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशाम् च पतये नमो। नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमः।